शुक्लांबरधरं विष्णुं शशिवर्णं सर्वभूतं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। ओम भुवः ओम स्वः ओम मखः ओम जनः ओम तपः ओम सत्यम् ओम संस्कृतवरेण्यं भगवो देवस्य धीमहि धियो यः प्रचोदयात्। ओम आभो ज्योतिरक्षामृतं ब्रह्मभूर्भुवस्सुरम्। ओम मुखाय नमः ओम एकदन्ताय नमः ओम कपिलाय नमः ओम गजकर्णकाय नमः ओम लंबोदराय नमः ओम विकटाय नमः ओम विघ्नराजाय नमः ओम विनायकाय नमः ओम धूमकेतवे नमः ओम गणाध्यक्षाय नमः ओम बालचंद्राय नमः ओम गजाननाय नमः ओम वक्रतुंडाय नमः ओम सूर्पकर्णाय नमः ओम हेरंबाय नमः ओम स्कंदपूर्वजाय नमः ओम सिद्धिविनायक स्वामी नमः। नानाविध परिमल पुष्पाणि समर्पयामि। ओम शांति शांति शांति। ओम भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षिभिर्यजत्राः स्थिरैरङ्गैः दृष्ट्वा संसर्तुनभिः वेशेम देवगिदं यदायुः स्वस्न इन्द्रो वृत्तस्रवाः स्वस्न पूषा विश्ववेदाः स्वस्न साक्ष्यो अरिष्टनेमिः स्वस्नो बृहस्पतिर्ददातु। ओम शांति शांति शांतिः। ओम नमस्ते गणपतिये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं कर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कल्पितं ब्रह्मासि त्वं साक्षादात्मासि नित्यं सुतं अस्मि सत्यं अस्मि अवत्वं माम् अवभक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानूत्सानमवशिष्यम् अवपुरस्तात् अवोत्तरादात् अवदक्षिणादात् अवस्वर्गादात् अवाधरादात् सर्वतो मां पाहि पाहि समन्दात्। द्वं वाङ्मयः त्वं चिन्मयः द्वमानन्दमयः त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं तत्तस्तिष्ठति सर्वं जगदिदं दैलयमेष्यति सर्वं जगदिदं वै प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं सत्त्वानिवास्पदानि त्वं गुणत्रयाधीतः त्वं अवस्थात्रयाधीतः त्वं देहत्रयाधीतः त्वं कालत्रयाधीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तिक्रियात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्सुरम्। गणादि पूर्वमुत्तार्य वर्णादि अनन्तरम् अनुस्वारप्रदरः अड्डेन्दरसिदं तारेण रुद्धं एतत्त्वम् अनुस्वरूपं गकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारशान्त्यरूपं बिन्दुरोत्तररूपं नादसन्धानं सकुंहिता छन्दिः शैषा गणेश विद्या गणगर्षिः निश्रुत गायत्री छन्दः गणपतिर्देवता। ओम गं गणपतिये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं सदृगस्तं पाशमुङ्कुशधारिणं तदं सवरदं हस्तैर्विप्राणं मुषध्वजं रक्तं लम्बोदरं सूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुभूषितं भक्तानुकम्बिनं देवं जगत्कारणमर्चितम् आविर्भूतं च सृष्ट्यादो प्रकृते पुरुषात्परम् एवं ध्यायेयो नित्यं स योगी योगिनाम्बरः। नमो गणाधिपतये नमो गणपतये नमः प्रमदपतये नमस्ते अस्तु लंबोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमः। ओम शांति शांति शांति।